युद्धपरिश्रान्तं समरे चिन्तया स्थिताम् रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थिताम् स्वाहा दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्य पवित्रामगस्तो भगवान् सदा स्वाहा राम राम महाबाहो शृणुगुह्यं सनातनम् येन सर्वानरिवत्स समरे विजयिष्यसे स्वाहा आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपं नित्यम् अक्षयं परमं शिवम् स्वाहा सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् स्वाहा रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम् ऊर्जयस्व विभस्वन्तं भास्करं भुवनेश्वरम् स्वाहा सर्वदेवात्मको ये स तेजस्वी रश्मिभावनः एष देवासुरगणः लोकान् पाति भवस्तिभिः स्वाहा एष ब्रह्मा च विष्णुश्च शिवस्कन्धः प्रजापतिः महेन्द्रो धनदाकालो यमः सोमो यमाम्पतिः स्वाहा पितरो वसवसाद्या अश्विनो मरुतो मनुः वायुर्वह्निः प्रदा प्राणा ऋतुकर्ता प्रभाकरः स्वाहा आदित्यस्तदिता सूर्यः खगपूषा गवस्तिमान् सुवर्णः शशिशोभानो हिरण्यरेता दिवाकरः स्वाहा हरिदस्वसहस्राति सप्तसप्तिः मरीचिमान् तिर्यो मदनः सम्भोस्त्रष्टा मार्कण्डकोसुमान् स्वाहा हिरण्यगर्भः शिशिरस्तपरो हस्करो रविः अग्निगर्भोदिते पुत्रः सङ्घाशिशिरनाशनः स्वाहा व्योमनाथस्तमो वेदे ऋग्यजोषामपारगः घनविष्टिरपामृत्यो विन्ध्यवेदे प्लवङ्गमः स्वाहा आतपे मण्डले मृत्यो पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तसर्वो भवद्भवः स्वाहा नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तुते स्वाहा नमः पूर्वाय गिरहे पश्चिमाय घ्रणे नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः स्वाहा जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः।